ॐ नमो भगवते वासुदेवाय। श्रीभगवानुवाच मया सक्तमना पार्थ योगं युञ्जन्मदाश्रया असंख्यं समग्रं मां यथा ज्ञास्यसि तत्क्षणम् ज्ञानं तेऽहं सविज्ञानं मीदं वक्ष्यामशेषतः यज्ज्ञात्वा नेह भूतो न ज्ञातव्यमवशिष्यते। मनुष्याणां सहस्रेषु कश्चित् यद्यति सिद्धये यत् तामपि सिद्धानं कश्चिन् मां वेत्ति तत्त्वतः। भूमिरापो नलो वायुः खं मनो बुद्धिरेव च अहंकार इत्ययं मे भिन्न प्रकृतिरष्टधा अपरेयमितस्तन्यमितस्तन्य प्रकृतिं विद्धि मे जीवभूतं महाबाहो ययेदं धार्यते जगत् इत्तद्योनीनि भूतानि सर्वाणीत्युपधारयः अहं कृत्स्नस्य जगत् प्रभवप्रलयस्तथा मत्तः परतरं नान्यत् किञ्चिदस्ति धनञ्जय। मयि सर्वमिदं प्रोतं सूत्रे मणिगणा इव रसोऽहमप्सु कौन्तेय प्रभास्मि शशिसूर्ययो प्रणवः सर्ववेदेषु शब्दः खे पौरुणं नृषु पुण्यो गन्धः पृथिव्यां च तेजश्चास्मि विभावसौ जीवनं सर्वभूतेषु तपश्चास्मि तपस्विषु बीजं मा सर्वभूतानां विद्धि पार्थ सनातनं बुद्धिर्बुद्धिमतामस्मि तेजस्तेजस्विनामहम् बलं बलवतां चाहं कामरागविवर्जितं धर्माविरुद्धो भूतेषु कामोऽस्मि भरतर्षभ। ये चैव सात्विका भावा राजसास्तामसाश्च ये मत्त एवेति तान् विद्धि न त्वहं तेषु ते मयि। त्रिभिर्गुणमैर्भावैर्रेभिः सर्वमिदं जगत् मोहितं नाभिजानाति मामेभ्यः परमव्ययम्। दैवी योषा गुणमयी मम माया दुरत्यया मामेव ये प्रपद्यन्ते मायामेतां तरन्ति ते। न मां दुष्कृन्तिनो मूढा प्रपद्यन्ते नराधमा माययापहृज्ञाना आसुरं भावमाश्रिता। चतुर्विधा भजन्ते मां जनाः सुकृतिनोऽर्जुन आर्तो जिज्ञासुरर्थार्थी ज्ञानी च भरतर्षभ। तेषां ज्ञाने नित्ययुक्त एकभक्तिर्विशेष्यते प्रियो हि ज्ञानिन्योतर्थमहं स च मम प्रियः। उदारा सर्व एवेते ज्ञानी त्वात्मैव मे मतम् आस्थितः स हि युक्तात्मा मामेवानुत्तमां गतिम्। बाहूनां जन्मनामन्ते ज्ञानवान् मां प्रपद्यते वासुदेवः सर्वमिति स महात्मा सुदुर्लभः।
ॐ नमो भगवते वासुदेवाय। श्रीभगवानुवाच मया सक्तमना पार्थ योगं युञ्जन्मदाश्रया असंख्यं समग्रं मां यथा ज्ञास्यसि तत्क्षणम् ज्ञानं तेऽहं सविज्ञानं मीदं वक्ष्यामशेषतः यज्ज्ञात्वा नेह भूतो न ज्ञातव्यमवशिष्यते। मनुष्याणां सहस्रेषु कश्चित् यद्यति सिद्धये यत् तामपि सिद्धानं कश्चिन मां वेत्ति तत्त्वतः। भूमिरापो नलो वायुः खं मनो बुद्धिरेव च अहंकार इत्ययं मे भिन्न प्रकृतिरष्टधा अपरेयमितस्तया प्रकृतिं विद्धि मे परं जीवभूतं महाबाहो ययेदं धार्यते जगत् इत्तद्योनीनि भूतानि सर्वाणीत्युपधारयः अहं कृत्स्नस्य जगत् प्रभव प्रलयस्तथा मत्तः परतरं नान्य किञ्चिदस्ति धनञ्जय। मयि सर्वमिदं प्रोतं सूत्रे मणिगणा इव रसोऽहमप्सु कौन्तेय प्रभास्मि शशिसूर्ययो प्रणवः सर्ववेदेषु शब्दः खे पौरुणं नृषु पुण्यो गन्धः पृथिव्यां च तेजश्चास्मि विभावसौ जीवनं सर्वभूतेषु तपश्चास्मि तपस्विषु बीजं मा सर्वभूतानां विद्धि पार्थ सनातनं बुद्धिर्बुद्धिमतामस्मि तेजस्तेजस्विनामहं बलं बलवतां चाहं कामरागविवर्जितं धर्माविरुद्धो भूतेषु कामोऽस्मि भरतर्षभ। ये चैव सात्विका भावा राजसास्तामसाश्च ये मत्त एवेति तान् वेद्धि न त्वहं तेषु ते मयि। त्रिभिर्गुणमैर्भावैर्रेभिः सर्वमिदं जगत् मोहितं नाभिजानाति मामेभ्यः परमव्ययम्। दैवी योषा गुणमयी मम माया दुरत्यया मामेव ये प्रपद्यन्ते मायामेतां तरन्ति ते न मां दुष्कृन्ति नो मूढा प्रपद्यन्ते नराधमा माययापहज्ञाना आसुरं भावमाश्रिता चतुर्विधा भजन्ते मां जनाः सुकृतिनोऽर्जुन आर्तो जिज्ञासुरर्थार्थी ज्ञानी च भरतर्षभ। तेषां ज्ञाने नित्ययुक्त एकभक्तिर्विशेष्यते प्रियो हि ज्ञानिन्योऽर्थमहं स च मम प्रियः। उदारा सर्व एवेते ज्ञानी त्वात्मैव मे मतम् आस्थितः स हि युक्तात्मा मामेवानुत्तमां गतिम्। बाहुनां जन्मनामन्ते ज्ञानवान् मां प्रपद्यते वासुदेवः सर्वमिति स महात्मा सुदुर्लभः।
ॐ नमो भगवते वासुदेवाय। श्रीभगवानुवाच मया सक्तमना पार्थ योगं युञ्जन् मदाश्रया असंख्यं समग्रं मां यथा ज्ञास्यसि तत्क्षणम् ज्ञानं तेऽहं सविज्ञानं मिदं वक्ष्यामशेषतः यज्ज्ञात्वा नेह भूतो न ज्ञातव्यमवशिष्यते। मनुष्याणां सहस्रेषु कश्चित् यद्दति सिद्धये यत् तामपि सिद्धानं कश्चिन् मां वेत्ति तत्त्वतः। भूमिरापो नलो वायुः खं बुद्धिरेव च अहङ्कार इत्ययं मे भिन्न प्रकृतिरष्टधा अपरेयमितस्तया प्रकृतिं विद्धि मे जीवभूतं महाबाहो ययेदं धार्यते जगत् इत्तद्योनीनि भूतानि सर्वाणीत्युपधारयः अहं कृत्स्नस्य जगत् प्रभव प्रलयस्तथा मत्तः परतरं नान्यत् किञ्चिदस्ति धनञ्जय मयि सर्वमिदं प्रोतं सूत्रे मणिगणा इव रसोऽहमप्सु कौन्तेय प्रभास्मि शशिसूर्ययो प्रणवः सर्ववेदेषु शब्दः खे पौरुणं नृषु पुण्यो गन्धः पृथिव्यां च तेजश्चास्मि विभावसौ जीवनं सर्वभूतेषु तपश्चास्मि तपस्विषु बीजं मा सर्वभूतानां विद्धि पार्थ सनातनं बुद्धिर्बुद्धिमतामस्मि तेजस्तेजस्विनामहं बलं बलवतां चाहं कामरागविवर्जितं धर्माविरुद्धो भूतेषु कामोऽस्मि भरतर्षभ ये चैव सात्विका भावा राजसास्तामसाश्च ये मत्त एवेति तान् वेद्धि न त्वहं तेषु ते मयि त्रिभिर्गुणमैर्भावैर्रेभिः सर्वमिदं जगत् मोहितं नाभिजानाति मामेभ्यः परमव्ययम् दैवी योषा गुणमयी मम माया दुरत्यया मामेव ये प्रपद्यन्ते मायामेतां तरन्ति ते न मां दुष्कृन्ति नो मूढा प्रपद्यन्ते नराधमा माययापहज्ञाना आसुरं भावमाश्रिता चतुर्विधा भजन्ते मां जनाः सुकृतिनोऽर्जुन आर्तो जिज्ञासुरर्थार्थी ज्ञानी च भरतर्षभ तेषां ज्ञाने नित्ययुक्त एकभक्तिर्विशेष्यते प्रियो हि ज्ञानिन्योऽर्थमहं स च मम प्रियः उदारा सर्व एवेते ज्ञानी त्वात्मैव मे मतम् अस्थितः स हि युक्तात्मा मामेवानुत् मां गतिं बाहुनां जन्मनामन्ते ज्ञानवान् मां प्रपद्यते वासुदेवः सर्वमिति स महात्मा सुदुर्लभः
ॐ नमो भगवते वासुदेवाय। श्रीभगवानुवाच मया सक्तमना पार्थ योगं युञ्जन् मदाश्रया असंख्यं समग्रं मां यथा ज्ञास्यसि तत्क्षणम् ज्ञानं तेऽहं सविज्ञानं मिदं वक्ष्यामशेषतः यज्ज्ञात्वा नेह भूतो न ज्ञातव्यमवशिष्यते। मनुष्याणां सहस्रेषु कश्चित् यद्यति सिद्धये यत् तामपि सिद्धानं कश्चिन् मां वेत्ति तत्त्वतः। भूमिरापो नलो वायुः खं मनो बुद्धिरेव च अहंकार इत्ययं मे भिन्न प्रकृतिरष्टधा अपरेयमितस्तन्यमितस्तन्यं प्रकृतिं विद्धि मे जीवभूतं महाबाहो ययेदं धार्यते जगत्। इत्तद्योनीनि भूतानि सर्वाणीत्युपधारयः अहं कृत्स्नस्य जगत् प्रभव प्रलयस्तथा मत्तः परतरं नान्यत् किञ्चिदस्ति धनञ्जय। मयि सर्वमिदं प्रोतं सूत्रे मणिगणा इव रसोऽहमप्सु कौन्तेय प्रभास्मि शशिसूर्ययो प्रणवः सर्ववेदेषु शब्दः खे पौरुणं नृषु पुण्यो गन्धः पृथिव्यां च तेजश्चास्मि विभावसौ जीवनं सर्वभूतेषु तपश्चास्मि तपस्विषु बीजं मा सर्वभूतानां विद्धि पार्थ सनातनं बुद्धिर्बुद्धिमतामस्मि तेजस्तेजस्विनामहम् बलं बलवतां चाहं कामरागविवर्जितं धर्माविरुद्धो भूतेषु कामोऽस्मि भरतर्षभ। ये चैव सात्विका भावा राजसास्तामसाश्च ये मत्त एवेति तान् विद्धि न त्वहं तेषु ते मयि। त्रिभिर्गुणमैर्भावैर्रेभिः सर्वमिदं जगत् मोहितं नाभिजानाति मामेभ्यः परमव्ययम्। दैवी योषा गुणमयी मम माया दुरत्यया मामेव ये प्रपद्यन्ते मायामेतां तरन्ति ते। न मां दुष्कृन्तिनो मूढा प्रपद्यन्ते नराधमा माययापहृज्ञाना आसुरं भावमाश्रिता। चतुर्विधा भजन्ते मां जनाः सुकृतिनोऽर्जुन आर्तो जिज्ञासुरर्थार्थी ज्ञानी च भरतर्षभ। तेषां ज्ञाने नित्ययुक्त एकभक्तिर्विशेष्यते प्रियो हि ज्ञानिन्योतर्थमहं स च मम प्रियः। उदारा सर्व एवेते ज्ञानी त्वात्मैव मे मतम् अस्थितः स हि युक्तात्मा मामेवानुत्तमां गतिम्। बाहुनां जन्मनामन्ते ज्ञानवान् मां प्रपद्यते वासुदेवः सर्वमिति स महात्मा सुदुर्लभः।
ॐ नमो भगवते वासुदेवाय। श्रीभगवानुवाच मया सक्तमना पार्थ योगं युञ्जन्मदाश्रया असंख्यं समग्रं मां यथा ज्ञास्यसि तत्क्षणम् ज्ञानं तेऽहं सविज्ञानं मिदं वक्ष्यामशेषतः यज्ज्ञात्वा नेह भूतो न ज्ञातव्यमवशिष्यते। मनुष्याणां सहस्रेषु कश्चित् यद्दति सिद्धये यत् तामपि सिद्धानं कश्चिन मां वेत्ति तत्त्वतः। भूमिरापो नलो वायुः खं मनो बुद्धिरेव च अहंकार इत्ययं मे भिन्न प्रकृतिरष्टधा अपरेयमितस्तन्या प्रकृतिं विद्धि मे परां जीवभूतं महाबाहो ययेदं धार्यते जगत्। इत्तद्योनीनि भूतानि सर्वाणीत्युपधारयः अहं कृत्स्नस्य जगत् प्रभव प्रलयस्तथा मत्तः परतरं नान्यत् किञ्चिदस्ति धनञ्जय। मयि सर्वमिदं प्रोतं सूत्रे मणिगणा इव रसोऽहमप्सु कौन्तेय प्रभास्मि शशि सूर्ययो प्रणवः सर्ववेदेषु शब्दः खे पौरुणं नृषु पुण्यो गन्धः पृथिव्यां च तेजश्चास्मि विभावसौ जीवनं सर्वभूतेषु तपश्चास्मि तपस्विषु बीजं मा सर्वभूतानां विद्धि पार्थ सनातनं बुद्धिर्बुद्धिमतामस्मि तेजस्तेजस्विनामहं बलं बलवतां चाहं कामरागविवर्जितं धर्माविरुद्धो भूतेषु कामोऽस्मि भरतर्षभ। ये चैव सात्विका भावा राजसास्तामसाश्च ये मत्त एवेति तान् वेद्धि न त्वहं तेषु ते मयि। त्रिभिर्गुणमैर्भावैर्रेभिः सर्वमिदं जगत् मोहितं नाभिजानाति मामेभ्यः परमव्ययम्। दैवी योषा गुणमयी मम माया दुरत्यया मामेव ये प्रपद्यन्ते मायामेतां तरन्ति ते। न मां दुष्कृन्तिनो मूढा प्रपद्यन्ते नराधमा माययापहृज्ञाना आसुरं भावमाश्रिता। चतुर्विधा भजन्ते मां जनाः सुकृतिनोऽर्जुन आर्तो जिज्ञासुरर्थार्थी ज्ञानी च भरतर्षभ। तेषां ज्ञाने नित्ययुक्त एकभक्तिर्विशेष्यते प्रियो हि ज्ञानिन्योऽर्थमहं स च मम प्रियः। उदारा सर्व एवेते ज्ञानी त्वात्मैव मे मतम् अस्थितः स हि युक्तात्मा मामेवानुद् मां गतिम्। बाहुनां जन्मनामन्ते ज्ञानवान् मां प्रपद्यते वासुदेवः सर्वमिति स महात्मा सुदुर्लभः।
ॐ नमो भगवते वासुदेवाय। श्रीभगवानुवाच मया सक्तमना पार्थ योगं युञ्जन्मदाश्रया असंख्यं समग्रं मां यथा ज्ञास्यसि तत्क्षणम् ज्ञानं तेऽहं सविज्ञानं मीदं वक्ष्यामशेषतः यज्ज्ञात्वा नेह भूतो न ज्ञातव्यमवशिष्यते। मनुष्याणां सहस्रेषु कश्चित् यद्दति सिद्धये यत् तामपि सिद्धानं कश्चिन् मां वेत्ति तत्त्वतः। भूमिरापो नलो वायुः खं बुद्धिरेव च अहङ्कार इत्ययं मे भिन्न प्रकृतिरष्टधा अपरेयमितस्तन्या प्रकृतिं विद्धि मे जीवभूतं महाबाहो ययेदं धार्यते जगत् इत्तद्योनीनि भूतानि सर्वाणीत्युपधारयः अहं कृत्स्नस्य जगत् प्रभव प्रलयस्तथा मत्तः परतरं नान्य किञ्चिदस्ति धनञ्जय मयि सर्वमिदं प्रोतं सूत्रे मणिगणा इव रसोऽहमप्सु कौन्तेय प्रभास्मि शशिसूर्ययो प्रणवः सर्ववेदेषु शब्दः खे पौरुणं नृषु पुण्यो गन्धः पृथिव्यां च तेजश्चास्मि विभावसौ जीवनं सर्वभूतेषु तपश्चास्मि तपस्विषु बीजं मा सर्वभूतानां विद्धि पार्थ सनातनं बुद्धिर्बुद्धिमतामस्मि तेजस्तेजस्विनामहं बलं बलवतां चाहं कामरागविवर्जितं धर्माविरुद्धो भूतेषु कामोऽस्मि भरतर्षभ ये चैव सात्विका भावा राजसास्तामसाश्च ये मत्त एवेति तान् वेद्धि न त्वहं तेषु ते मयि त्रिभिर्गुणमैर्भावैर्रेभिः सर्वमिदं जगत् मोहितं नाभिजानाति मामेभ्यः परमव्ययम् दैवीयोषा गुणमयी मम माया दुरत्यया मामेव ये प्रपद्यन्ते मायामेतां तरन्ति ते न मां दुष्कृन्ति नो मूढा प्रपद्यन्ते नराधमा माययापहज्ञाना आसुरं भावमाश्रिता चतुर्विधा भजन्ते मां जनाः सुकृतिनोऽर्जुन आर्तो जिज्ञासुरर्थार्थी ज्ञानी च भरतर्षभ तेषां ज्ञाने नित्ययुक्त एकभक्तिर्विशेष्यते प्रियो हि ज्ञानिन्योतर्थमहं स च मम प्रियः उदारा सर्व एवेते ज्ञानी त्वात्मैव मे मतम् अस्थितः स हि युक्तात्मा मामेवानुत् मां गतिं बाहुनां जन्मनामन्ते ज्ञानवान् मां प्रपद्यते वासुदेवः सर्वमिति स महात्मा सुदुर्लभः
ॐ नमो भगवते वासुदेवाय। श्रीभगवानुवाच मया सक्तमना पार्थ योगं युञ्जन् मदाश्रया असंख्यं समग्रं मां यथा ज्ञास्यसि तत्क्षणम् ज्ञानं तेऽहं सविज्ञानं मिदं वक्ष्यामशेषतः यज्ज्ञात्वा नेह भूतो न ज्ञातव्यमवशिष्यते। मनुष्याणां सहस्रेषु कश्चित् यद्यति सिद्धये यत् तामपि सिद्धानं कश्चिन् मां वेत्ति तत्त्वतः। भूमिरापो नलो वायुः खं बुद्धिरेव च अहंकार इत्ययं मे भिन्न प्रकृतिरष्टधा अपरेयमितस्तया प्रकृतिं विद्धि मे परां जीवभूतं महाबाहो ययेदं धार्यते जगत्। इत्तद्योनीनि भूतानि सर्वाणीत्युपधारयः अहं कृत्स्नस्य जगत् प्रभव प्रलयस्तथा मत्तः परतरं नान्य किञ्चिदस्ति धनञ्जय। मयि सर्वमिदं प्रोतं सूत्रे मणिगणा इव रसोऽहमप्सु कौन्तेय प्रभास्मि शशिसूर्ययो प्रणवः सर्ववेदेषु शब्दः खे पौरुणं नृषु पुण्यो गन्धः पृथिव्यां च तेजश्चास्मि विभावसौ जीवनं सर्वभूतेषु तपश्चास्मि तपस्विषु बीजं मा सर्वभूतानां विद्धि पार्थ सनातनं बुद्धिर्बुद्धिमतामस्मि तेजस्तेजस्विनामहम् बलं बलवतां चाहं कामरागविवर्जितं धर्माविरुद्धो भूतेषु कामोऽस्मि भरतर्षभ। ये चैव सात्विका भावा राजसास्तामसाश्च ये मत्त एवेति तान् विद्धि न त्वहं तेषु ते मयि। त्रिभिर्गुणमैर्भावैर्रेभिः सर्वमिदं जगत् मोहितं नाभिजानाति मामेभ्यः परमव्ययम्। दैवी योषा गुणमयी मम माया दुरत्यया मामेव ये प्रपद्यन्ते मायामेतां तरन्ति ते। न मां दुष्कृन्तिनो मूढा प्रपद्यन्ते नराधमा माययापहृज्ञाना आसुरं भावमाश्रिता। चतुर्विधा भजन्ते मां जनाः सुकृतिनोऽर्जुन आर्तो जिज्ञासुरर्थार्थी ज्ञानी च भरतर्षभ। तेषां ज्ञाने नित्ययुक्त एकभक्तिर्विशेष्यते प्रियो हि ज्ञानिन्योतर्थमहं स च मम प्रियः। उदारा सर्व एवेते ज्ञानी त्वात्मैव मे मतम् अस्थितः स हि युक्तात्मा मामेवानुत्तमां गतिम्। बाहुनां जन्मनामन्ते ज्ञानवान् मां प्रपद्यते वासुदेवः सर्वमिति स महात्मा सुदुर्लभः।
ॐ नमो भगवते वासुदेवाय। श्रीभगवानुवाच मया सक्तमना पार्थ योगं युञ्जन्मदाश्रया असंख्यं समग्रं मां यथा ज्ञास्यसि तत्क्षणम् ज्ञानं तेऽहं सविज्ञानं मिदं वक्ष्यामशेषतः यज्ज्ञात्वा नेह भूतो न ज्ञातव्यमवशिष्यते। मनुष्याणां सहस्रेषु कश्चित् यद्दति सिद्धये यत् तामपि सिद्धानं कश्चिन मां वेत्ति तत्त्वतः। भूमिरापो नलो वायुः खं मनो बुद्धिरेव च अहंकार इत्ययं मे भिन्न प्रकृतिरष्टधा अपरेयमितस्तन्या प्रकृतिं विद्धि मे परां जीवभूतं महाबाहो ययेदं धार्यते जगत् इत्तद्योनीनि भूतानि सर्वाणीत्युपधारयः अहं कृत्स्नस्य जगत् प्रभव प्रलयस्तथा मत्तः परतरं नान्यत् किञ्चिदस्ति धनञ्जय। मयि सर्वमिदं प्रोतं सूत्रे मणिगणा इव रसोऽहमप्सु कौन्तेय प्रभास्मि शशिसूर्ययो प्रणवः सर्ववेदेषु शब्दः खे पौरुणं नृषु पुण्यो गन्धः पृथिव्यां च तेजश्चास्मि विभावसौ जीवनं सर्वभूतेषु तपश्चास्मि तपस्विषु बीजं मा सर्वभूतानां विद्धि पार्थ सनातनं बुद्धिर्बुद्धिमतामस्मि तेजस्तेजस्विनामहं बलं बलवतां चाहं कामरागविवर्जितं धर्माविरुद्धो भूतेषु कामोऽस्मि भरतर्षभ। ये चैव सात्विका भावा राजसास्तामसाश्च ये मत्त एवेति तान् वेद्धि न त्वहं तेषु ते मयि। त्रिभिर्गुणमैर्भावैर्रेभिः सर्वमिदं जगत् मोहितं नाभिजानाति मामेभ्यः परमव्ययम्। दैवी योषा गुणमयी मम माया दुरत्यया मामेव ये प्रपद्यन्ते मायामेतां तरन्ति ते। न मां दुष्कृन्तिनो मूढा प्रपद्यन्ते नराधमा माययापहृज्ञाना आसुरं भावमाश्रिता। चतुर्विधा भजन्ते मां जनाः सुकृतिनोऽर्जुन आर्तो जिज्ञासुरर्थार्थी ज्ञानी च भरतर्षभ। तेषां ज्ञाने नित्ययुक्त एकभक्तिर्विशेष्यते प्रियो हि ज्ञानिन्योऽर्थमहं स च मम प्रियः। उदारा सर्व एवेते ज्ञानी त्वात्मैव मे मतम् आस्थितः स हि युक्तात्मा मामेवानुत्तमां गतिम्। बाहुनां जन्मनामन्ते ज्ञानवान् मां प्रपद्यते वासुदेवः सर्वमिति स महात्मा सुदुर्लभः।
ॐ नमो भगवते वासुदेवाय। श्रीभगवानुवाच मया सक्तमना पार्थ योगं युञ्जन्मदाश्रया असंख्यं समग्रं मां यथा ज्ञास्यसि तत्क्षणम् ज्ञानं तेऽहं सविज्ञानं मिदं वक्ष्यामशेषतः यज्ज्ञात्वा नेह भूतो न ज्ञातव्यमवशिष्यते। मनुष्याणां सहस्रेषु कश्चित् यद्यति सिद्धये यत् तामपि सिद्धानं कश्चिन् मां वेत्ति तत्त्वतः। भूमिरापो नलो वायुः खं बुद्धिरेव च अहंकार इत्ययं मे भिन्न प्रकृतिरष्टधा अपरेयमितस्तन्या प्रकृतिं विद्धि मे जीवभूतां महाबाहो ययेदं धार्यते जगत् इत्तद्योनीनि भूतानि सर्वाणीत्युपधारयः अहं कृत्स्नस्य जगत् प्रभव प्रलयस्तथा मत्तः परतरं नान्यत् किञ्चिदस्ति धनञ्जय। मयि सर्वमिदं प्रोतं सूत्रे मणिगणा इव रसोऽहमप्सु कौन्तेय प्रभास्मि शशिसूर्ययो प्रणवः सर्ववेदेषु शब्दः खे पौरुणं नृषु पुण्यो गन्धः पृथिव्यां च तेजश्चास्मि विभावसौ जीवनं सर्वभूतेषु तपश्चास्मि तपस्विषु बीजं मा सर्वभूतानां विद्धि पार्थ सनातनं बुद्धिर्बुद्धिमतामस्मि तेजस्तेजस्विनामहम् बलं बलवतां चाहं कामरागविवर्जितं धर्माविरुद्धो भूतेषु कामोऽस्मि भरतर्षभ। ये चैव सात्विका भावा राजसास्तामसाश्च ये मत्त एवेति तान् वेद्धि न त्वहं तेषु ते मयि। त्रिभिर्गुणमैर्भावैर्रेभिः सर्वमिदं जगत् मोहितं नाभिजानाति मामेभ्यः परमव्ययम्। दैवीयोषा गुणमयी मम माया दुरत्यया मामेव ये प्रपद्यन्ते मायामेतां तरन्ति ते। न मां दुष्कृन्ति नो मूढा प्रपद्यन्ते नराधमा माययापहृज्ञाना आसुरं भावमाश्रिता। चतुर्विधा भजन्ते मां जनाः सुकृतिनोऽर्जुन आर्तो जिज्ञासुरर्थार्थी ज्ञानी च भरतर्षभ। तेषां ज्ञाने नित्ययुक्त एकभक्तिर्विशेष्यते प्रियो हि ज्ञानिन्योतर्थमहं स च मम प्रियः। उदारा सर्व एवेते ज्ञानी त्वात्मैव मे मतम् अस्थितः स हि युक्तात्मा मामेवानुत्तमां गतिम्। बाहुनां जन्मनामन्ते ज्ञानवान् मां प्रपद्यते वासुदेवः सर्वमिति स महात्मा सुदुर्लभः।
ॐ नमो भगवते वासुदेवाय। श्रीभगवानुवाच मया सक्तमना पार्थ योगं युञ्जन् मदाश्रया असंख्यं समग्रं मां यथा ज्ञास्यसि तत्क्षणम् ज्ञानं तेऽहं सविज्ञानं मिदं वक्ष्यामशेषतः यज्ज्ञात्वा नेह भूतो न ज्ञातव्यमवशिष्यते। मनुष्याणां सहस्रेषु कश्चित् यद्यति सिद्धये यत् तामपि सिद्धानं कश्चिन् मां वेत्ति तत्त्वतः। भूमिरापो नलो वायुः खं बुद्धिरेव च अहंकार इत्ययं भिन्नप्रकृतिरष्टधा अपरेयमितस्तन्यं प्रकृतिं विद्धि मे परां जीवभूतं महाबाहो ययेदं धार्यते जगत्। इत्तद्योनीनि भूतानि सर्वाणीत्युपधारयः अहं कृत्स्नस्य जगत् प्रभवप्रलयस्तथा मत्तः परतरं नान्यत् किञ्चिदस्ति धनञ्जय। मयि सर्वमिदं प्रोतं सूत्रे मणिगणा इव। रसोऽहमप्सु कौन्तेय प्रभास्मि शशिसूर्ययो प्रणवः सर्ववेदेषु शब्दः खे पौरुणं नृषु पुण्यो गन्धः पृथिव्यां च तेजश्चास्मि विभावसौ जीवनं सर्वभूतेषु तपश्चास्मि तपस्विषु बीजं मा सर्वभूतानां विद्धि पार्थ सनातनं। बुद्धिर्बुद्धिमतामस्मि तेजस्तेजस्विनामहम् बलं बलवतां चाहं कामरागविवर्जितं धर्माविरुद्धो भूतेषु कामोऽस्मि भरतर्षभ। ये चैव सात्विका भावा राजसास्तामसाश्च ये मत्त एवेति तान् विद्धि न त्वहं तेषु ते मयि। त्रिभिर्गुणमैर्भावैर्रेभिः सर्वमिदं जगत् मोहितं नाभिजानाति मामेभ्यः परमव्ययम्। दैवीयोषा गुणमयी मम माया दुरत्यया मामेव ये प्रपद्यन्ते मायामेतां तरन्ति ते। न मां दुष्कृन्तिनो मूढा प्रपद्यन्ते नराधमा माययापहृज्ञाना आसुरं भावमाश्रिता। चतुर्विधा भजन्ते मां जनाः सुकृतिनोऽर्जुन आर्तो जिज्ञासुरर्थार्थी ज्ञानी च भरतर्षभ। तेषां ज्ञाने नित्ययुक्त एकभक्तिर्विशेष्यते प्रियो हि ज्ञानिन्योतर्थमहं स च मम प्रियः। उदारा सर्व एवेते ज्ञानी त्वात्मैव मे मतम् अस्थितः स हि युक्तात्मा मामेवानुत्तमां गतिम्। बाहुनां जन्मनामन्ते ज्ञानवान् मां प्रपद्यते वासुदेवः सर्वमिति स महात्मा सुदुर्लभः।